श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये चतुर्थः अङ्गपादः, तत्र दशमम् अधिकरणं तद्भूताधिकरणम्। अत्र अस्मिन् अधिकरणे ये परम् आश्रमात् च्युताः भवन्ति, च्युताः प्रच्युताः, प्रकर्षेण च्युताः, तेषां कृते अनधिकारः स्फुटं प्रतिपाद्यते। ब्रह्मविद्यायाम् आश्रमप्रच्युतानां कृते सर्वथा अनधिकारः। तत्कथमिति आलोकयामः। तद्भूतस्य तु नातद्भावो जैमिनेरपि नियमात् तद्रूपाभावेभ्यः न चाधिकारिकमपि पतनानुमानात् तदयोगात् उपपूर्वमपीत्येके भावमशनवत्तदुक्तम् बहिस्तूभयथापि स्मृतेराचाराच्च इति सूत्रचतुष्टयात्मकम् इदं तद्भूताधिकरणम्। तदादौ अस्य अधिकरणस्य पारायणम्। नैष्ठिकवैखानसपरिव्राजकानां स्वाश्रमेभ्यः प्रच्युतानामपि विद्याधिकारः अस्ति उत न इति संशयः। विधुरादिवत् जपादिभिरपि अनुग्रहसम्भवात् अस्त्येव अधिकारः इति पूर्वः पक्षः। राद्धान्तस्तु नैष्ठिकादीनां स्वाश्रमभ्रष्टानां प्रायश्चित्ताभावस्मरणात् शिष्टबहिष्कृतत्वाच्च तेषाम् अनधिकारः इति पूर्वः पक्षः इति सिद्धान्तः। सूत्रार्थस्तु तद्भूतस्य तु नातद्भावः नैष्ठिकादिभूतस्य अतथाभावो न तथा संभवति, न संभवति। कुतः? तद्रूपाभावेभ्यः शास्त्रे नियमात्। तद्रूपाभावाः नैष्टिकाद्याश्रमधर्माभावाः तेभ्यो नियच्छन्ति हि शास्त्राणि। ब्रह्मचर्याचार्यकुलवासी तृतीयोऽत्यन्तमात्मानम् आचार्यकुले अवसादयन् इति नैष्ठिकस्य तत्रैव नियमः। अरण्यमियात् ततो पुनरेयात् इति च वैखानसस्य। सन्न्यस्य अग्नीन् न पुनरावर्तयेत् इति च परिव्राजकस्य। अतएव एतेषाम् अनाश्रमित्वेन अवस्थानाभावात् विद्याधिकारो न संभवति इति जैमिनेरपि अभिगीतोऽयम्। न च आधिकारिकमपि पतनानुमानात् तदयोगात्। आधिकारिकम् अधिकारलक्षणोक्तम् अवकीर्ण्यपशुश्च तद्वत् इत्येतत् प्रायश्चित्तं नैष्ठिकस्य न संभवति। कुतः?
पतनानुमानान् नैष्ठिकस्य तदयोगात् तस्य हि पतनं स्मर्यते प्रायश्चित्ताभाववचनेन। आरूढो नैष्ठिकं धर्मं यस्तु प्रच्यवते द्विजः प्रायश्चित्तं न पश्यामि येन शुध्येत् स आत्मः। अतः उपकुर्वाणः ब्रह्मचारिविषयम् आधिकारिकम् उपपूर्वमपीत्येके भाववचनवत्तदुक्तम्। एके प्रायश्चित्तभावमपि मन्यते यतः उपपूर्वम् उपपादकमिदम् अशनवत् मध्वचनादिनिषेधतत्प्रायश्चित्तवत् भवत्येवेत्यर्थः। कुतः उपकुर्वाणब्रह्मचारिणः उक्तमाधिकारिकम् अस्यापि भवति। तदुक्तं स्मृतिकारैः उत्तरेषाञ्चैतदविरोधी इति उपकुर्वाणे ब्रह्मचारिणि उक्तो धर्मः उत्तरेषाञ्चाश्रमिणां स्वाश्रमविरोधी भवत्येवेत्यर्थः। उभयतापि उपपातकित्वे महापातकित्वेपि नैष्ठिकात् प्रच्युतो बहिर्भूतः कर्माधिकारात् प्रायश्चित्तं न पश्यामीति स्मृतेः आचाराच्च वर्जयन्त्येनं शिष्टाः विद्योपदेशादौ। यद्यपि कल्मषनिर्हरणाय कैश्चित् प्रायश्चित्तमुपदिश्यते तथापि कर्माधिकारापादिनी आपादनी शुद्धिः तेषां न सम्भवति इत्यभिप्रायः इति तद्भूताधिकरणम्। अथ स्वाम्याधिकरणम्। स्वामिनः फलश्रुतेः इत्यात्रेयः आर्त्विज्यमित्यौडुलोमिः तस्मै परिक्रियते इति सूत्रद्वयात्मकम् इदमपि अधिकरणम्। उद्गीठाद्युपासनं किं यजमानेनानुष्ठेयम् उत ऋत्विजा इति संशयः। यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति क्रतुवीर्यवत्तरत्वफलं यजमानस्येति दहरोपासनादिवत् यजमानेन अनुष्ठेयमिति पूर्वः पक्षः। कर्माङ्गाश्रयत्वारस्योपासनस्य कर्मणश्च आर्त्विज्यत्वेन एतदपि ऋत्विजा अनुष्ठेयं गोदोहनादिवत् इति राद्धान्तः। सूत्रार्थस्तु स्वामिनः यजमानस्य उद्गीठाद्युपासने कर्तृत्वम्। कुतः तस्यैव फलश्रुतेः इत्यात्रेयो मन्यते। आर्त्विज्यमित्यौडुलोमिः तस्मै परिक्रियते। कृत्वङ्गत्वेन कृत्वधिकृतस्यैव अस्मिन्नुपासने अधिकारात् क्रतोश्च आर्त्विज्यत्वेन एतदप्यार्त्विज्यम् इति औडुलोमिः आचार्यो मन्यते। यजमानफलसाधनत्वेऽपि क्रतोः तदनुष्ठानाय हि ऋत्विक् परिक्रियते इति स्वाम्यधिकरणम्। श्रीमते रामानुजाय नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्थितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः
अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीयः साधनाध्यायः। तत्र चतुर्थः पादः। तत्र तद्भूताधिकरणं नामकं दशमम् अधिकरणम्। अत्र विधुराधिकरण आनन्तरिके अधिकरणे विधुराणां कृते ब्रह्मविद्यायाम् अधिकारम् उक्त्वा ये परम् आश्रमात् च्युताः भवन्ति तेषां कृते अनधिकारमपि पुनः स्पष्टयति। यद्यपि विधुरः अनाश्रमी तथापि तत्कृते अनाश्रमी न तिष्ठेत् इत्याकारकं वाक्यमपि आपद्विषयम् इत्येवं रूपेण उपपाद्य विधुरस्य ब्रह्मविद्यायाम् अधिकारं स्पष्टयति। अग्नौ अधिकारः धर्मपत्न्यादीनाम् अभावात् न भवितुमर्हति इत्येतावदेव उपपाद्य तेषां कृते तदङ्गभूतरूपेण धर्माणां विद्यमानत्वात् अधिकारः वर्तते इत्युपपादयन्ति। सत्येन दानेन तपसा अनाशकेन इत्यादि ब्रह्मविद्या साधनत्वेन रूपेण विहितानां धर्माणां तत्र विद्या सहकारित्वेन रूपेण विद्यमानत्वात् तेषां कृते अधिकारो वर्तते इत्युपपाद्य इदानीं ये परम् आश्रमाच्युताः भवन्ति तेऽपि एकरीत्या अनाश्रमिणः एव, परन्तु विधुरः आश्रमात् प्रच्युतः न। एते तु आश्रमात् च्युताः। अतः आश्रमात् प्रच्युतानां कृते ब्रह्मविद्यायाम् अधिकारो नास्ति इति स्पष्टयति। नाम त्रिषु एकस्मिन् आश्रमे चतुर्षु एकस्मिन् आश्रमे सः तिष्ठेदेव, नियमेन तिष्ठेदेव इत्यभिप्रायः। आश्रमधर्मस्य अनिवार्यत्वं नियतत्वञ्च अनेन साधितं भवति। सः किमपि विधिवशात् आश्रमात् बहिरागतः, एते तु आश्रमात् च्युताः। च्युताः इति चेत् पापकर्मादिकं कृत्वा तत्र विद्यमानाः, तत्तादृशानां कृते अधिकारो नास्ति। नाम यस्मिन् कस्मिन् अपि आश्रमे नियमेन वितिष्ठन्नेव सः ब्रह्मविद्यायाः नाम उपासनादिकं कुर्यात् इत्यर्थः। ब्रह्मविद्याम् उपासीत इत्यर्थः।
तत् स्पष्टयन्ति। नैष्ठिकवैखानस परिव्राजकानां गृहस्थस्तु आश्रमे एव वर्तते। नैष्ठिकब्रह्मचारी निशेषेण ब्रह्मचर्ये स्थितः। निशेषेण ब्रह्मचर्ये स्थितिः इति चेत् गुरुकुले एव वासः। गुरुकुलात् प्रतिनिवृत्तः अपि न भवेत्। तत्रैव गुरोः सन्निधौ तन्नियमे पूर्णरूपेण स्वां समर्प्य वितिष्ठेत्। तत् एकं नैष्ठिकब्रह्मचर्यं। द्वितीयं वैखानसाश्रमः। वैखानसाश्रमः इति चेत् तदेव वानप्रस्थाश्रमः। एवं परिव्राजकः इति चेत् सन्यासी। सन्यासमुपादाय आश्रमं अन्यत् गृहस्थाश्रमादिकं परित्यज्य सन्यासमुपादाय पुनः किञ्चित् कालानन्तरम् अहं गृहस्थः एव भवामि अथवा ब्रह्मचर्ये वितिष्ठामि अथवा वैखानसाश्रमे भविष्यामि इति कृत्वा पुनः समायाति चेत् तदानीं तस्मात् आश्रमात् सः च्युतः। गुरुकुलात् प्रतिनिवृत्तः न भवेत्, नाम स्नातकः न भवेत्। स्नातको भूत्वा ग्रामं गृहं समागच्छति चेत् तदानीं सः तस्मात् आश्रमात् बहिर्भूतः। शीघ्रमेव सः गृहस्थः भवेत्। तदानीमेव, तावत्पर्यन्तं तत्कृते अधिकारो नास्ति। अतः आग्नेयादिव्रतादिकं व्रतस्वीकारः व्रतपरित्यागः। व्रतस्वीकारं करोति चेत् सः व्रती भवति। अनन्तरं व्रतस्य परित्यागं करोति। तत्परित्यागं करोति चेत् तदनन्तरं सः गार्हस्थ्यस्य कृते अधिकारी भवति। नैष्ठिकोऽपि न, इतः गृहस्थोऽपि न, मध्ये तिष्ठति चेत् तदानीम् अनाश्रमी, आश्रमाच्युतः। सः ब्रह्मविद्यायाः अधिकारी न भवति। एवं वानप्रस्थाश्रमं वैखानसाश्रमं स्वीकृत्य पुनर्निवर्तते चेत् ब्रह्मचर्याश्रमे निवर्तते, अथवा सः तस्मात् च्युतः सन् गृहस्थो भवामि इत्येवं रूपेण वितिष्ठते, तदानीमपि सः तस्मात् आश्रमात् च्युतः। अतः सोऽपि तत्र अधिकारी भवितुं नार्हति इत्येवं। तदत्र आश्रमप्रच्युतानाम् अनधिकारः एव इति स्पष्टयति। तद्भूतस्य नातद्भावो जैमिनेरपि नियमात् तद्रूपाभावेभ्यः न च आधिकारिकमपि पतनानुमानात् तदयोगात् उपपूर्वमपीत्येके भावमचनवत्तदुक्तं बहिस्तुभयथापि स्मृतेराचाराच्च। नैष्ठिकवैखानसपरिव्राजकानां स्वाश्रमेभ्यः प्रच्युतानां, तदाश्रमे विद्यमानानां कृते तु अस्त्येव। नैष्ठिकब्रह्मचर्याश्रमे, वैखानसाश्रमे, परिव्राजकाश्रमे सः भवति चेत् तदानीं तु तत्कृते विद्यायाम् अधिकारो अस्ति। तेभ्यः आश्रमेभ्यः प्रच्युतः भवति चेत् विद्यायाम् अधिकारो अस्ति उत न इति संशयः। यतोपि विधुरोपि स्वाश्रमात् बहिरागतः एव खलु, अतः तद्दृष्ट्या तत्कृते अस्ति चेत् एतेषां कृते अपि कदाचित् भवेदेव। तदानीम् आश्रमप्रच्यवनं
इत्याकारकमपि न हि कदापि नियतं भवति अथवा न हि कदापि नियमरूपं भवति। आश्रमप्रच्यवनेपि ब्रह्मविद्यायां तु अधिकारो अस्त्येव इति कृत्वा आश्रमधर्मः नियतः न भवति। नियमरूपेण आश्रमे एव स्थेयम् इति न भवति। तदानीम् आश्रमः नियमः एव न स्यात् इति कदाचित् स्थितिः समागच्छेत्। अतः स्पष्टयन्ति विधुरादिवत् जपादिभिरपि यथा विधुरादयः जपादिना ब्रह्मविद्यायाः कृते अधिकारिणः भवन्ति, तदानीं एतेषां कृतेपि जपादिना एव अनुग्रहो भवितुमर्हति इति कृत्वा आश्रमाच्युताः अपि ब्रह्मविद्यायाः अधिकारिणः इति अस्त्येव अधिकारः तद्वत् इति प्रबले पूर्वपक्षे प्राप्ते उच्यते। राद्धान्तस्तु नैष्ठिकारीणां स्वाश्रमभ्रष्टानां प्रायश्चित्ताभावस्मरणात्। स्व आश्रमात् नैष्ठिकादयः भ्रष्टाः भवन्ति चेत्, च्युताः भवन्ति चेत् तेषां कृते तु प्रायश्चित्तमेव न प्रोक्तम्। एवञ्च न केवलं प्रायश्चित्तं नास्ति इति, ये परं शिष्टाः पूर्वजाः आचारशीलाः नियमादिरहिताः पूर्वजाः तैः सर्वैः अपि सत्सम्प्रदाये ते बहिष्कृताः अपि भवन्ति। नाम तादृश ब्रह्मविद्याधिकारिणः एते न भवितुमर्हन्ति इत्येवं रूपेण ते बहिष्कृताः अपि दूरीकृताः अपि। अतः एते तत्र ब्रह्मविद्यायाः कृते अधिकारिणो न भवितुमर्हन्ति इति कारणद्वयं हेतुद्वयं प्रदर्श्य तेषां कृते स्वाश्रमभ्रष्टानां कृते अधिकारो नास्ति इति उपपादयति। कथं तद्भूतस्य तु न कुतः अतद्भावः जैमिनेः अपि नियमात्। नैष्ठिकादिभूतस्य अतथाभावः न संभवति। नैष्ठिकादिना विद्यमानः अतद्भूतो भवति चेत्, नैष्ठिकादिना सहितः न भवति चेत्, तस्माद् विरहितः भवति चेत् वैखानसः एव तिष्ठेत्, परिव्राजकः एव तिष्ठेत्, तस्य कृते अतथाभावः यो वर्तते सः न संभवति। यः नैष्ठिको भूतः भवतः तद्भूतः तदाश्रमे भूतः तत्कृते तु अतद्भावः न भवति। कदाचित् अहं तदाश्रमे भवामि, कदाचित् तदाश्रमे न भवामि इत्येवं रूपेण अतद्भावः न संभवति, अतथाभावः न संभवति। कुतः? शास्त्रे नियमात्। तद्रूपाभावेभ्यः शास्त्रे नियमस्य विद्यमानत्वात् नियमात् तद्रूपाभावेभ्यः तद्रूपे ये परं न भवन्ति, नैष्ठिकादिरूपेण न भवन्ति, वैखानसादिरूपेण न भवन्ति, तेषां कृते नियमस्य दर्शनात् नैष्ठिकाद्याश्रमधर्माभावः तेभ्यः नियच्छन्ति शास्त्राणि। ये परं तस्मात् बहिर्भूताः तेषां कृते तदाश्रमात् बहिर्भूतानां कृते एतत् अधिकारः न भवति। कुतः इति चेत् तेषां कृते तत्तदाश्रमे एव नियमं शास्त्रम् उपपादयति। कथं? ब्रह्मचर्याचार्यकुलवासी ब्रह्मचारी इति चेत् सः ब्रह्मचारी आचार्यकुलवासी, ब्रह्मचार्याचार्यकुलवासी, आचार्यस्य कुले एव सः गुरुकुले एव वितिष्ठे।
आचार्यकुलवासी ब्रह्मचारी। तृतीयः अत्यन्तमात्मानं यदि कदाचित् सः नैष्ठिकरूपेण नियमरूपेण ब्रह्मचार्याश्रमे एव निवसितुं भवितुम् अभिलषति तदानीं सः आत्मानं स्वात्मानम् आचार्यकुले एव अवसादयन् तिष्ठेत्। स्वाम् आचार्यकुले एव अवसादयन् परिपूर्णरूपेण तत्रैव नियमरूपेण स्वां पूर्णरूपेण समर्पयन् तत्रैव सः वितिष्ठेत्। तत्रैव आचार्यकुले एव भवेत्। नैष्ठिकस्य तु तत्रैव नियमः। यदि तस्मात् गृहमागतः नाम ब्रह्मचर्यं परिपूरितवान् गार्हस्थ्यमपि न गृहीतवान् तदानीं सः नैष्ठिकः न भवति, नैष्ठिकात् प्रच्युतः। अतः सः ब्रह्मविद्यायाः अधिकारी न भवति। एवं द्वितीयं वैखानसः अरण्यमीयात् ततो पुनरेयात्। सः यः अरण्यम् इयात् अरण्यस्य प्रवेशमकरोत् एकान्तप्रवेशमकरोत् पूर्णरूपेण सः पुनरेयात् पुनः सः न एयात् पुनः एयात् न पुनः आगमनं तस्य कृते न भवेत्। पुनरेयादित्येवं रूपेण पुनर्प्रतिनिवृत्तिः नास्ति इत्यर्थः। नाम एकम् आश्रमं गतवान् चेत् तस्मात् प्रतिनिवृत्तिः नाम पुनः अहं गृहस्थो भवामि गार्हस्थ्यमेव अहं पुनः स्वीकृत्य वितिष्ठामि इत्येवं रूपेण भवितुं नार्हति इत्यर्थः। इति च वैखानसस्य। एवं सन्न्यासी अग्नीन् न पुनरावर्तयेत्। सन्यासी अभवत् सः पुनः अग्नेः आवर्तनं न कुर्यात्। अग्नीन् न आवर्तयेत् पुनरः अग्नेः ग्रहणं न कुर्यात्। यदि पुनः अग्नेः ग्रहणं करोति सः गृहस्थधर्मस्य स्वीकारं कृतवान् नाम प्रतिनिवृत्तिनियमः नास्ति इत्यर्थः। एवं प्रतिनिवृत्तिनियम अभावं शास्त्रं स्पष्टरूपेण नियच्छति। अतः ये परं प्रतिनिवृत्ताः स्वाश्रमात् प्रतिनिवृत्ताः स्वाश्रमात् भ्रष्टाः तेषां कृते तु अत्र अधिकारो नास्ति। कुतः? ये परं स्व आश्रमात् प्रतिनिवृत्ताः तेषां कृते किमपि प्रायश्चित्तं नास्ति। नाम नैष्ठिकब्रह्मचर्य आश्रमादपि भवान् निवृत्तो भव तदानीं तत्कृते इदं प्रायश्चित्तम् इति न विहितं। वैखानसाश्रमात् नाम वानप्रस्थाश्रमात् पुनः प्रतिनिवृत्तो भूत्वा गृहस्थो भवितुमर्हति। तदर्थं तु इदं प्रतिनिवृत्तिप्रायश्चित्तम् इति किमपि प्रायश्चित्तं न विहितम्। एवं परिव्राजकरूपेण सन्न्यासग्रहणमकरोत् त्रिदण्डकाषायादिकं स्वीचकार आश्रमग्रहणमभूत्। इदानीम् अहम् एतदाश्रमस्य नियमं सोढुं न शक्नोमि अतः अहं पुनरपि प्रतिनिवृत्तो भवामि। कुत्र? नाम वैखानसाश्रमं प्रति वा पुनर्गृहस्थाश्रमं प्रति वा प्रतिनिवृत्तो भवामि इत्येवं रूपेण पुनः आगन्तुम् अवकाशो नास्ति। आगत्य एतत् प्रायश्चित्तं कृत्वा तदाश्रमे भवितुमर्हति इत्येवं रूपेण प्रायश्चित्तविधानमपि कुत्रापि न अवलोक्यते। प्रायश्चित्तविधानाभावात् पुनर्निवृत्तेः पूर्णरूपेण स्पष्टरूपेण वाक्यैः निषेधात् वाक्यं प्रमाणमपि अस्ति एवञ्च प्रायश्चित्तमपि न श्रूयते। अतः इमे
स्वाश्रमात् भ्रष्टाः ये परं स्वाश्रमभ्रष्टाः ते आश्रमधर्माणः न भवन्ति आश्रमधर्मपरिपालनरहिताः इमे भ्रष्टाः तत्कृते ब्रह्मविद्यायै अधिकारिणो न भवन्ति पठन्ति अतः अत एव एतेषाम् अनाश्रमित्वेन अवस्थानाभावात् विद्याधिकारो न सम्भवति इति जैमिनेरपि अविगीतोऽयम् अतः जैमिनेः नियमात् इत्येवं रूपेण जैमिनेरपि नाम जैमिनेः अपि अभिप्रायेण अयं नियमः उपाहितः इत्यर्थः विद्याधिकारः न सम्भवति एकदृष्ट्या तु एते आश्रमभ्रष्टाः अनाश्रमिणः अपि न विधुरः तु अनाश्रमी एते तु आश्रमं स्वीकृत्य तस्मात् प्रतिनिवृत्ताः भ्रष्टाः च्युताः अभवन् अतः विधुरापेक्षया एतेषां मध्ये विद्यमानः भेदः यो वर्तते तं जैमिनिमतानुगुणम् उपपादयति जैमिनी अपि एतेषाम् अनाश्रमित्वं न वदति नाम विधुरस्य तु अनाश्रमित्वम् एतेषां तु आश्रमभ्रष्टत्वमेव अतः अनाश्रमित्वस्थान अवस्थान अभावात् आश्रमभ्रष्टानाम् अनाश्रमित्वावस्थानम् इत्येवं रूपेणापि नास्ति अतः एतेषां कृते अधिकारः न सम्भवति नाम तत्र तद्विद्यायामेव कर्मानुष्ठाने अपि अधिकारः नास्ति पुनः प्रतिनिवृत्तः गृहस्थाश्रमम् आगतवान् अतः पुनः अग्निम् उपादाय अग्नि उपासनादिकं करोमि इत्येवं रूपेण भवति चेत् परित्यक्तं पुनः सः स्वीकर्तुमपि नार्हति पुनः स्वीकर्तुं प्रायश्चित्तादिकमपि न कुत्रापि उद्विहितम् अतः जैमिनेरपि अयमभिप्रायः इत्येवं रूपेण तु स्फुटो भवति अतः भगवान् व्यासः एतेषाम् आश्रमभ्रष्टानां भिन्नानां च अनधिकारं विद्यायां स्पष्टयति अतः विद्याधिकारो न सम्भवति इति जैमिनेरपि अविगीतमिति चेत् जैमिनेरपि एतत् स्वीकृतमेव तेषां कृतेपि तद्विषये विरोधो नास्ति इत्यभिप्रायः न च आधिकारिकमपि पतनानुमानात् तदयोगात् तत्र अधिकारलक्षणोक्तम् अवकीर्णपशुश्च तद्वत् इति पूर्वमीमांसायां सूत्रम् अवकीर्णपशुश्च तद्वत् इत्येतत् प्रायश्चित्तं नैष्ठिकस्य न सम्भवति कुतः पतनानुमानात् नैष्ठिकस्य तदयोगात् तस्य हि पतनं स्मर्यते प्रायश्चित्ताभाववचनेन कुत्र उच्यते आरूढो नैष्ठिकं धर्मं यस्तु प्रच्यवते द्विजः प्रायश्चित्तं न पश्यामि येन शुध्येत् स आत्मः अतः उपकुर्वाण ब्रह्म विषयम् आधिकारिकम् तत्र अवकीर्णपशुश्च इत्येवं रूपेण एकं न्यायम् उपादाय तत्र उपपादयति तत्र एषः नैष्ठिकब्रह्मचारी ब्रह्मचर्याश्रमं निष्ठया स्वीकृतवान् स्वां सः गुरुकुले एव अवसादयेत् यदि सः
तद्विहाय बहिराय आगच्छति तदानीं नैष्ठिकधर्मात् सः च्युतः। तत्कृते तु आत्मघाती इत्येवं रूपेण उपपादयन्ति। एवमेव वैखानसाश्रमे वर्तते तस्मात् प्रतिनिवृत्तः सोऽपि आत्मघाती। एवं परिव्राजकाश्रमं स्वीकृतवान् तस्मात् प्रतिनिवृत्तः तदानीं सोऽपि आत्मः आत्मघाती। स्वां स्वयं आत्मानं हन्ति इत्यर्थः। हननं करोति आत्मः। तत्तादृशस्य आत्मघातिनः कृते प्रायश्चित्तं न पश्यामि, प्रायश्चित्तमेव नास्ति। परन्तु पशुयागसन्दर्भे अवकीर्णपशुः तेन स्वीकुर्यात् इत्येवं रूपेण उपपादितं खलु। तेन इति चेत् नैष्ठिकेन, नैष्ठिकात् बहिरागतेन इति चेत् तत्र यद्यपि तत्र अवकीर्णपशुश्च इत्येवं रूपेण उक्तं, परन्तु सः अवकीर्णपशुस्वीकारार्थम् उपपादनं तु उपकुर्वाणब्रह्मचारी इत्येवं रूपेण विद्यमानस्य कृते, नाम उपसमीपे यः करोति, कर्तुम् उद्युक्तः भवति तत्तादृशः ब्रह्मचारी, नाम उपकुर्वाणब्रह्मचारी इति चेत् सहयोगी ब्रह्मचारी इत्येवं रूपेण अर्थः। तत्र पशुयागसन्दर्भे अवकीर्णपशुः तत्कृते इत्येवं रूपेण उपपादितं खलु। अतः सः उपकुर्वाणब्रह्म, सः तत्र अधिकारी भवत्येव इत्येवं रूपेण दर्शितप्रायमेव भवति खलु इति कदाचित् प्रश्नः भवेत्। तदानीं स्पष्टयति तत् नैष्ठिकब्रह्मचारी विषयकमपि नास्ति। नैष्ठिकब्रह्मचारीतः प्रच्युतः यः तत्तादृशस्य कृतेपि नास्ति। तत्तु उपपादनम् उपकुर्वाणब्रह्मचारी विषयकम्। अतः स्पष्टयन्ति आधिकारिकमपि अधिकारात् उपपादितं तत् अवकीर्णपशुः। अधिकारात् उपपादित पशूनां मध्ये भेदः। सः मुख्यः पशुः, अपरः अवकीर्णपशुः। अवकीर्णपशुः तत्कृते उपपादितं खलु इति चेत् तत्कृते अधिकारः इति मा चिन्तयन्तु। तत् नैष्ठिकात् प्रच्युतस्य कृते नोक्तं, तत्तु उपकुर्वाणब्रह्मचारी विषयकम्। उपकुर्वाणब्रह्मचारी नैष्ठिकात् प्रच्युतः इत्येवं रूपेण नास्ति। अतः स्पष्टयन्ति तत् उपकुर्वाणब्रह्मचारी विषयकम् उक्तम् आधिकारिकं। तदपि उत्तरेषाञ्च एतत् अविरोधी। उपकुर्वाणे ब्रह्मचारिणे उक्तो धर्मः उत्तरेषाञ्च आश्रमिणां स्वाश्रम अविरोधी भवत्येव। नाम यः उपकुर्वाणब्रह्मचारी इत्येवं रूपेण भवति तत्कृते उक्तम् अवकीर्णपशुसन्दर्भादिकम्। अतः अवकीर्णपशुसन्दर्भादिकम् उपादाय तदाधारेण एतेषां ब्रह्मचारिणां नैष्ठिकात् प्रच्युतानां वा अन्येषाञ्च अवकाशो अस्ति इत्येवं रूपेण न चिन्तनीयं। जैमिनिः तत्तादृशम् उपपादनम् उपकुर्वाणब्रह्मचारी विषयकमेव उपपादितम् इत्येवं रूपेण स्पष्टयन्ति। अतः पतन अनुमानेन तत्तादृशम् उपपादनं न दर्शनीयं। तत् कथम् इति अग्रे स्पष्टयन्ति अग्रिमसूत्रे। पश्यन्तु, अतः उपकुर्वाणब्रह्मचारी विषयम् आधिकारिकम्। एके प्रायश्चित्तभावमपि मन्यते। यतः
उपपूर्वम् उपपादकमिदम्। एतत् नाम इदं प्रच्यवनम् आश्रमात् प्रच्यवनम् इत्याकारकं यद् वर्तते तत् पातक महापातक उपपातकादीनां मध्ये उपपादकरूपेण भवति। कथम् इति चेत् मध्वशनादिवत् मधु अशनं नाम सुरापानं, मधुस्वीकारः सुरापानम्, अशनं नाम अन्येषां विरुद्धानाम् आहाराणाम् अविहितानां कलञ्जादीनां मांसादीनां शोणितादीनाम् अशनं तत्सर्वमपि निषिद्धम्। एवञ्च यथा उपपातकादिकं निषिद्धमपि प्रायश्चित्तेन तत् निरस्तं भवति, तद्वत् एतदपि उपपातकमेव खलु। उपपूर्वमपि इत्येके भावम् अशनवत्। एतत् सर्वमपि उपपूर्वं पातकं परन्तु उपपातकम् इत्येवं रूपेण मन्यन्ते। उपपादकमिदमित्येवं रूपेण मन्यन्ते। कथम्? अशनवत् मध्वशनादिवत् इत्यर्थः इति। सत्यम् इति भवत्येव इत्येवं रूपेण उच्यते चेत् कुतः तदुक्तं? कुतः? उपपूर्वकब्रह्मचारिणः उपकुर्वाणब्रह्मचारिणः उक्तमाधिकारिकम् अस्यापि भवति। तदुक्तं स्मृतिरकारैः उत्तरेषाञ्च एतत् अविरोधी। नाम उत्तरेषाञ्च नाम अन्य अग्रे वर्तते खलु आश्रमः, नाम वैखानसाश्रमः एवञ्च सन्न्यासाश्रमः। तेषाम् आश्रमिणां कृतेपि एषः धर्मः एषः आश्रमविरोधी भवत्येव। नाम एतत् पातकादिकं मध्वशनादिकम्। अतः एतेषां कृते अभक्षभक्षणम् अपानपानम् एतत् सर्वमपि उपपादकं भवति खलु। तद्वत् एतदपि उपपादकरूपेण भवति वा इति चेत् तत्तादृशानां कृते तु तस्मात् आश्रमात् पतनमेव विहितम्। उभयथापि उपपातकित्वे महापातकित्वेपि नैष्ठिकात् सः प्रच्युतः बहिर्भूतः एव भवति, कर्माधिकारी न भवति। अतः पातक उपपातकादि आधारेणापि एतेषाम् आश्रमात् प्रच्यवनम् इत्येवं रूपेण नास्ति। तत्र तु तादृशस्य कृते कदाचित् तत्र प्रायश्चित्तादिकं वर्तते। अतः प्रायश्चित्तं कृत्वा सः तत्र अधिकारी भवति। परन्तु अत्र एतस्य कृते आश्रमाच्युतस्य कृते प्रायश्चित्तमेव नास्ति। सः पातकी वा भवेत् उपपातकी वा भवेत्। पातकी इति चेत् महापातकी, महापातकम् इत्याकारकं तु उक्तमेव। तद्वत् ब्रह्महत्या सुरापानम् इत्यादिरूपेण। एवञ्च उपपातकित्वं भवति चेदपि उपपातकित्वं वा अस्तु पातकित्वं वा भवतु, परन्तु तस् आश्रमात् च्युतः चेत् सः बहिर्भूतः एव। कुतः? पातके उपपातके च कदाचित् कुत्रचित् किञ्चिदिव प्रायश्चित्तं परिदृश्यमानं भवति। महापातके प्रायश्चित्तमपि नास्ति। यथा महापातके प्रायश्चित्तं न भवति,
तद्वत् एतद्विषये कुत्रापि प्रायश्चित्तं भवति वा इति चेत् अत्रापि प्रायश्चित्तस्य उपलब्धिर्नास्ति। अतः नैष्ठिकादिभ्यः प्रच्युतः, नैष्ठिकात् प्रच्युतः, वैखानसात् प्रच्युतः, एवञ्च परिव्राजकादपि प्रच्युतः, बहिर्भूतः एव भवति, कर्माधिकारी न भवति इति जैमिनिरेव कर्माधिकारस्य निरसनं करोति। यश्च कर्माधिकारी न भवति सः उपासनाधिकारी अपि न भवति। अत एव खलु स्त्रीशूद्राणाम् अनधिकारः इत्येवं रूपेणापि उच्यते कर्माधिकाराभावात्। कर्माधिकारो नास्ति चेत् किं भवति इति चेत् अविद्यानिरसनं न भवति, प्रारब्धादिकर्मनिरसनं न भवति, पापप्रच्युतिः न भवति। अतः एते अधिकारिणः उपासनस्य कृते न भवितुमर्हन्ति। अतः इमे विद्याधिकारिणः न आश्रमच्युतः विद्याधिकारी न भवितुमर्हति इति स्पष्टरूपेण अभिप्रायम्। एते जैमिनेः मतमपि अवलम्ब्य तदनुगुणत्वेनैव रूपेण उपपादयन्ति। जैमिनिमतेपि कदाचित् एतेषां ब्रह्मचारिणां कृते पशुयागादिषु अवकाशो अस्ति खलु इति चेत् तत् नैष्ठिकब्रह्मचर्यात् च्युतस्य कृतेन योऽयम् उपकुर्वाणब्रह्मचारी नाम ब्रह्मचर्याश्रमे एव विद्यमानः सन् योऽयं गुरुः आचार्यः स्वस्य आश्रमे विद्यमानः सन् कार्येषु निष्ठः भवति, नाम अग्निकार्येषु निरतो भवति, तत्कृते यः उपकारं करोति, सहयोगं करोति, सः उपकुर्वाणब्रह्मचारी। योऽयम् उपकुर्वाणब्रह्मचारी वर्तते तदीयपातादिकं पापादिकं नाम उपपूर्वकपापादिकं नाम उपपातकादिकं भवति चेत् तत्कृते एव तत्र प्रायश्चित्तं विहितं। नैष्ठिकब्रह्मचर्यात् प्रच्युतस्य कृते प्रायश्चित्तं तु न विहितं। कथं न विहितम् इति चेत् उत्तरेषाञ्च आश्रमाणां कृते ये विद्यमानानां कृते च्युतानां कृते तस्मात् उत्तमाश्रमेषु भूत्वा अग्रिमाश्रमेषु उत्तरेषु आश्रमेषु नाम उत्तराश्रमम् इति चेत् वैखानसाश्रमः, उत्तराश्रमः इति चेत् सन्न्यासाश्रमः, तत्र विद्यमानः अपि सः पातकी भवति चेत् तत्र विद्यमानः चेत् पातकी भवति चेत् उपपादकी भवति चेत् तदानीं तत्कृते प्रायश्चित्तं तत्र उपलभ्यमानं भवेत्। परन्तु तस्मात् च्युतः भवति चेत् तत्कृते यथा तत्र प्रायश्चित्तं नोक्तं तथा अस्मिन्नपि नैष्ठिकब्रह्मचर्याश्रमेपि प्रच्युतस्य कृते प्रायश्चित्तं तु इदं किमपि कथमपि न भवितुमर्हति। अतः पातक उपपातकादीनां कृते यत्किमपि प्रायश्चित्तं विहितं खलु तद्वत् आश्रमप्रच्युतस्य कृतेपि कदाचित् प्रायश्चित्तादिकं भवितुमर्हति इति न चिन्तयेत्। तस्य निषेधः स्पष्टरूपेण जैमिनिना महर्षिणा कृतः। अतः ते कर्मणि अनधिकारमेव उपपादयन्ति आश्रमप्रच्युतानां कृते। यथा कर्मणि अनधिकारम् आश्रमप्रच्युतानां कृते जैमिनिः आचार्यः उपपादयति तथा आश्रमप्रच्युतो भवति चेत् उपासनस्य कृतेपि एते अधिकारिणः न भवन्ति, अनधिकारिणः एव भवन्ति। अतः स्पष्टयन्ति नैष्ठिकात् प्रच्युतः बहिर्भूतः। कस्मात् बहिर्भूतः? कर्माधिकारात् बहिर्भूतः। अत एव तत्र उपपादयन्ति प्रायश्चित्तं न पश्यामि इति। कुत्र प्रायश्चित्तं न पश्यामि इत्युक्तं खलु पूर्वमेव। प्रायश्चित्तं न पश्यामि इत्येवम् एतेषां कृते प्रायश्चित्तस्य कथमपि उपलब्धिः
न भवितुमर्हति इत्यर्थः। आश्रमात् च्युतः द्विजः तत्कृते न भवति इत्येवं रूपेण आग्नेयरहस्य स्मृतिवचनम् अत्रिस्मृतिवचनं च वाक्यं स्मृतेः आचाराच्च वर्जयन्त्येनं शिष्टाः। स्मृतिरपि अस्ति एवञ्च आचारोऽपि तादृशः एव। अतः आदौ एव उपपादितं खलु प्रायश्चित्त अभावस्मरणात् शिष्टबहिष्कृतत्वाच्च। शिष्टैः एते बहिष्कृताः नाम विद्योपदेशादौ शिष्टाः एतान् आश्रमभ्रष्टान् वर्जयन्ति। यद्यपि कल्मषनिर्हरणाय कैश्चित् प्रायश्चित्तम् उपदिश्यते तथापि कर्माधिकार आपादिनी शुद्धिः तेषां न संभवति इत्यभिप्रायः। यद्यपि केचन किञ्चिदिव तेषां कृतेपि प्रायश्चित्तम् उपपादयन्ति, परन्तु तेन प्रायश्चित्तेन केवलं निर्हरणं नाम नाशः नाम पापविमोचनं भवतु इत्येवं रूपेण उपपादयन्ति, परन्तु कर्मणि अधिकारस्तु तेन न भवत्येव। कर्माधिकाराभावात् कर्माधिकार आधारेण यत् प्रारब्धादिकं विनष्टं भवेत् तत्तु न भवत्येव। अतः ब्रह्मविद्यायाम् अधिकारिणः इमे न भवितुमर्हन्ति। अतः कर्माधिकार आपादिनी शुद्धिर्नास्ति। अतः कर्माधिकारं एते न प्राप्नुवन्ति इत्यभिप्रायः। यथा कर्माधिकारं न प्राप्नुवन्ति इमे इत्येवं रूपेण जैमिनिना आचार्येण उपपादितं तथा आश्रमप्रच्युताः इमे विद्यायामपि अधिकारिणः न भवितुमर्हन्ति शुद्धेरभावात् इत्यभिप्रायः। तेषां न संभवति इत्यभिप्रायः इति जैमिनि आचार्येण कर्माधिकाराभावः यथा उक्तः तथैव उपासनाधिकाराभावः अपि महर्षिणा व्यासेन एतस्मिन् अधिकरणे आश्रमप्रच्युतानां कृते उपपादितं। तद्भूतस्य तु नातद्भावो जैमिनेरपि नियमात् तद्रूपाभावेभ्यः न च आधिकारिकमपि पतनानुमानात् तदयोगात् उपपूर्वमपीत्येके भाववचनवत् तदुक्तं। बहिस्तूभयथापि स्मृतेः आचाराच्च। यद्यपि केचन पातक उपपातकादिवत् एतेषां कृतेपि अधिकारः भवितुमर्हति इत्येवं रूपेण उपपादयतीव भाति, परन्तु उभयोरपि बहिर्भूतत्वमेव एते उपपादयन्ति। पातक उपपातकित्वेपि नैष्ठिकात् प्रच्युतो भवति चेत् तस्य कृते तु अधिकारः कर्माधिकारः न भवत्येव इत्येवं रूपेण उपपादयन्ति। आरूढो नैष्ठिकं धर्मं यस्तु प्रच्यवते द्विजः इति तमाश्रमम् आरूढवान् चेत् तस्मात् च्युतो भवति चेत् तत्कृते प्रायश्चित्तं नास्ति। यदि कदाचित् किञ्चिदिव पापनिर्हरणार्थं प्रायश्चित्तं वर्तते इत्येवं रूपेण उपपादयन्ति चेदपि शिष्टैः पूर्वजैः अनङ्गीकृतत्वात् अत्र एतेषां कृते अधिकारः न भवत्येव इत्यभिप्रायः इति। कुतः? शुद्धेरभावात्। कर्माधिकार आपादिनी शुद्धिः नास्ति, अतः कर्माधिकारो न भवति। कर्माधिकार आपादिनी शुद्धिरेव नास्ति चेत् उपासनाधिकार आपादिनी शुद्धिरपि नास्ति, अतः तेषां कृते अधिकारो नास्ति इति स्पष्टयन्ति इत्यभिप्रायः इति। तद्भूताधिकरणं श्रीमते रामानुजाय नमः। अथ अग्रे स्वाम्याधिकरणम् एकसूत्रकं यद्यपि, परन्तु समयः अतीतः, अतः अग्रिमे वर्गे आरभ्य।